इतिहासपुराणाभ्यां वेदं समुपगृहयेत् बिभेत्यल्पश्रुताद् वेदो मामयं प्रतिरिष्यति कार्ष्णं वेदमिमं विद्वान् श्रावयित्वार्थमश्नुते भ्रूणहत्यकृतं चापि पापं जह्यान्न न य इमं शुचिरध्यायं पठेत् पर्वणि अधीतं भारतं तेन कृत्स्नं स्यादिति मे मति यश्चेमं शृणुया नित्यम् आर्षं श्रद्धा समन्वितः सदीर्घमायुः कीर्तिं च स्वर्गतिं चाप्नुयान्नरः चत्वार एकतो वेदा भारतं चाकमेकतः समागतैः सुरर्षिभिस्तुल्यामारोपितं पुरा महत्त्वे च गुरुत्वे च ध्रियमाणं ततोऽधिकं महत्वात् भारत्वाच्च महाभारतमुच्यते निरुक्तमस्य यो वेद सर्वपापैः प्रमुच्यते तपो न कल्कोऽध्ययनं न कल्कः स्वाभाविको वेदविधिर्न प्रसह्य न कल्कस्तान्येव भावोपहतानि कल्कः